सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनस्तं नमामि हरिं परं। नमस्कारः, स्वागतम्। कक्षा संख्या वर्तते 45-उत्तर-चतुश्शततमी 445 क्लास, 445th क्लास, आगस्ट मासस्य 22 दिनाङ्कः। गतकक्षायां जानन्ति भवन्तः, अस्माभिः अभ्यासः प्रारब्धः आसीत्। एकः एव श्लोकः पठितः। वस्तुतः श्लोकसङ्ख्या गीतायां तु त्रयोदशमः श्लोकः। तं पठित्वा तत्सम्बन्धि अभ्यासः अपि प्रारब्धः अस्माभिः। 46 अभ्यासः अस्माभिः प्रारब्धः आसीत्। अस्मिन् अभ्यासे 9 अंशाः सन्ति। 9 अंशेषु 4 अंशाः कृताः अस्माभिः। 4 points have been covered by us in the previous class. Today we have to take on from the fourth, त्रयः अंशाः एव कृताः। चतुर्थांशः अद्य करणीयः अस्ति। श्लोकानुसारं विभक्ति निर्देशं कुरुत इति। इदम् इति पदस्य प्रथमा विभक्तिः इति निर्दिष्टमत्र। इमं केवलं तत्र विभक्तिः न सूचितव्या, का वा विभक्तिः अत्र लेखनीया। इममिति किम्? द्वितीय, केवलं द्वितीय। अयम् इमौ इमे इमम् एनम् इमौ एनौ इमान् एनानिति द्वितीया। द्वितीयायाम् एकवचनम् इमम् इति पुल्लिङ्गे। मया विभक्तिमात् केवलम् अस्मच्छब्दः, दकारान्त अस्मच्छब्दः न तृतीया। षष्ठी कथं भवति? मया तृतीया। अहं मां मया इति तृतीया, मह्यम् इति चतुर्थी, मत् इति पंचमी, मम मे इति षष्ठी, मयि इति सप्तमी। स्मरन्तु, मनोरथं नो द्वितीया। मनोरथः मनश्शब्दः नपुंसकः लिङ्गकः, परन्तु मनोरथ इति पुल्लिङ्गशब्दः। मनोरथम् इति पुंलिङ्गे अस्ति, अतः द्वितीयायाम् अस्ति। द्वितीया। मे को वा शब्दः अत्र षष्ठी विभक्तिः। शब्दः कः शब्दः? अस्मच्छब्दः, दकारार्थः अस्मच्छब्दः। मम मे इति वैकल्पिकं रूपं। मम मे न विस्मर्तव्यं। तत्र मम मे इति द्वितीयायां, चतुर्थ्यां, षष्ठ्यां रूपद्वयमस्ति तत्र। मह्यं मां मा इति द्वितीयायां, चतुर्थ्यां मह्यं मे इति, षष्ठ्यां मम मे इति। सो मे षष्ठी। धनं नपुंसकलिङ्ग अथवा प्रथमा वा भवतु, द्वितीया वा भवतु। सो दीस् आर् द विभक्तिस्। इमं द्वितीया, मया तृतीया, मनोरथं द्वितीया, मे षष्ठी, धनं प्रथमा वा द्वितीया वा। सन्धि करणीयं। सन्धिं कुरुत। पुनः धनम् इति एतयोः द्वयोः सन्धि करणेन पुनर्धनमिति भवति विसर्गसन्धिः तत्र। पुनः गच्छति इति पुनर्गच्छति, पुनः ददाति पुनर्ददाति। सर्वत्र विसर्गस्य रेफ भवति। पुनः मे पुनर्मे, एवमेव पुनः जन्म पुनर्जन्म, पुनः अपि पुनरपि, पुनरपि जननं पुनरपि मरणं, पुनरपि जननी जठरे शयनं, यह संसारे बहु दुस्तारे पाहि मुरारे। पुनः अस्ति पुनरस्ति, पुनः अवलोकनं पुनरवलोकनं, पुनः आवृत्तिः पुनरावृत्तिः। सर्वत्र
विसर्गस्य रेफ रेफादेशः. सो अयं विसर्गसन्धिः. षष्ठांशः उचितरूपं रिक्तस्थाने लिखत. Now what is to be given? मया लब्धं लभ क्तान्ते लब्धमिति भवति. मया गम क्तान्ते किं भवति? न क्तान्त श्रीनिवास. यदि लभ क्त लब्धं भवति गम क्तान्त कथं विस्मरति भवान्? गतं गत गत गतं गम क्त क्तान्ते केवलं त अवशिष्टं अवशेषः खलु. एवमेव गम इति धातोः मकारस्य लोपः भवति गत इति भवति. मया प्राप्त प्राप्तं मया प्राप्तं. मया लब्धं I got it. मया गतं I went gone by me. और मया प्राप्तं obtained by me I obtained it. मया दाक्त दत्तं मया दत्तं given by me I gave. मया सर्वत्र कर्मणि प्रयोगे मया उपयुज्यते खलु. इट इज यूज्ड ओनली इन पैसिव वॉइस. श्रुक्त श्रुतं मया श्रुतं I heard by me. एवं रूपेण मया लब्धं मया गतं मया प्राप्तं मया दत्तं मया श्रुतम् इति सर्वत्र तान्त प्रयोग दर्शितः. यथोदाहरणं क्रियापदं लिखत. किं लेखनीयम्? अत्र एकवचनं द्विवचनं बहुवचनं. लृट् उत्तम पुरुष. ओके. आप यदि प्र इति उपसर्गेण सह आप धातोः मेलनं क्रियते योजनं क्रियते प्राप्स्ये इति लृटि भविष्यति काले उत्तमपुरुषे भवति. प्राप्स्ये इति उत्तमपुरुष. ऊपा इति अस्ति खलु. यदि प्रथमपुरुषः भवति प्राप्स्यते प्राप्स्येते प्राप्स्यन्ते प्राप्स्यसे मध्यमपुरुष. प्राप्स्येते प्राप्स्यध्वे उत्तमपुरुषे प्राप्स्ये प्राप्स्यावहे प्राप्स्यामहे दत्तमस्ति. इदानीम् आप एवमेव आप्स्ये श्रीनिवास आप्स्यावहे आप्स्यामहे उत्तमपुरुषे. आप्स्ये आप्स्यावहे आप्स्यामहे. याच एकं रूपं दत्तमस्ति अत्र. याचिष्ये याचिष्यावहे याचिष्यामहे. I will request beg. आप्स्ये I will get. प्राप्स्ये I will get. आप्स्ये प्राप्स्ये both mean same. एते द्वे क्रियापदे समानार्थं समानार्थ द्योतके. किं श्रीनिवास? प्राप्स्ये इति उक्ते अपि आप्स्ये इति अर्थः भवति. आप्स्ये इति उक्ते प्राप्स्ये इति अर्थः भवति. अर्थः समानः. याच याचना. याचिष्ये याचिष्ये I will beg. याचिष्यावहे we will both beg. We all will beg इति प्रथमपुरुष उत्तमपुरुषे. क्षम्यतां. शक् इति धातोः शक् मर्षणे शक्यति शक्यते. This is ubhayapadi actually. So it is atmanepada we have to do here. Shakshye shakshye shakshyavehe shakshyavehe. बहुवचन रूपं तत्र दत्तमस्ति अतः क्लेशः न भवति. शक्ष्ये शक्ष्यावहे शक्यः. आङ्ग्ल अर्थः कथं भवति? I will be able to. शक्ष्ये I will be able to इति. प्राप्स्ये याचिष्ये शक्ष्ये इति रूपाणि एकवचने. उचितं योजनं योजयत. शक् इति धातोः शक्नोति इति रूपमपि भवति श्रीनिवास. शक्नोति शक्नुतः शक्नुवन्ति इति. न शक्यते इति प्रायः प्रयोगः भवति शक्तौ इति अर्थे. नौ मया जॉइन उचितं योजनं योजयतु. मया किं किं मनोरथं. नो नो मया इति तृतीयान्ते तृतीया विभक्तौ अस्ति खलु. मया किं पदं तत्र?
मनोरथं न मया इति, मया लब्धम् इति। उपरि अस्ति खलु, उपरि षष्ठांशे प्रथम उदाहरणं मया लब्धमिति। इट इज हियर ओनली न, मया लब्धम् इन द सिक्स्थ। But ga prapsya is also there. What is that? The ga is prapsye. Prapsya is labdham. Then manoratham. I will get my desire. Aham manoratham prapsye. I will get my desire fulfilled. Iti bhavati. Parantu maya labdham, maya shrutam, maya patitam, maya krutam. साधारणतया श्रीनिवास तत्र क्तान्त प्रयोगः कर्मणि एव भवति। यदा क्तान्त पदं प्रयुज्यते तर्हि कर्मणि वाक्यं भवति। वाक्यं कर्मणि मया उक्तं, मया श्रुतं, मया पठितं, मया लिखितं, सर्वत्र मया इति तृतीया आगच्छति खलु। एवं भविष्यति न न धनं भविष्यति, भविष्यति धनं मां चिन्तयामि। प्राप्स्ये मनोरथम्। ओके, इदं ओके वेट ए मिनिट, जस्ट ए मिनिट। भविष्यति अस्ति न, कथम् अस्ति भवति? न, इदम् अस्ति, दिस् इज देयर। भविष्यति धनं, धनं भविष्यति, देयर विल बी मनी। सो क शुड बी जॉइंड विथ वन। प्राप्स्ये मनोरथम्, इदम् अस्ति। पुनः रैपिडली, शीघ्रगत्या, मया लब्धं, भविष्यति धनं, प्राप्स्ये मनोरथम्, इदम् अस्ति। इदानीम् अन्तिमः अंशः। अत्र प्रदत्तान् शब्दान् प्रयुज्य वाक्यनिर्माणं वा? इदं नपुंसकलिङ्गे एकं वाक्यम् आवश्यकम्। इदं जगत् मया सृष्टम्। भवान् श्रीनिवासः खलु। इदं जगत् मया सृष्टम् इति साधुवाक्यम्। इदं जगं क्षम्यताम्, इदं जगत् मया सृष्टम् इति कृष्णेन कथितं, तत्र श्रीनिवासेन न कथितं। भगवता श्रीकृष्णेन गीतायां तत्र उद्घोषितमस्ति, इदं जगत् मया सृष्टमिति साधुवाक्यं। वाक्यं तु साधु। इदं मम पुस्तकमिति एकं लघुवाक्यं रचयितुं शक्यते खलु। इदं मम पुस्तकम्, इदं मम गृहम्, इदं मम वाहनं, किमपि नपुंसके। यतोहि इदमिति अत्र नपुंसकशब्दे एव तत्र प्रयोगः करणीयः। प्रथमा, ओ दट्टु प्रथमा, यू हैव डन इट। इदं जगत् ईश्वरेण भगवता नारायणेन सृष्टम्। इदं मम पुस्तकम् अपि साधुवाक्यं यते। इदम् अगेन, इदं पुल्लिंग प्रथमा, अगेन प्रथमा। पुल्लिंगे किं भवति? इदं शब्दः कथं भवति? प्रथमायाम् अयम्, इमौ, इमे, अयम्, इमौ, इमे। अयं मम पिता, अयं मम गुरुः, इमौ मम भ्रातरौ, इमौ मम भ्रातरौ, दीज आर माय टू ब्रदर्स। इमे मम सुहृदः, इमे मम सुहृदः। एकवचने वा द्विवचने वा बहुवचने वा एकं वाक्यं तत्र यदि निर्मातुं शक्यते तर्हि साधु। इदं सो अयं मम गुरुः, अयं मम पिता, अयं मम प्रथम समाप्तम्। इदानीं प्र आप, प्र उपसर्ग आप धातोः कर्तरि आत्मनेपदे लृट् भविष्यति काले, आत्मनेपदे। इतः पूर्वम् अस्माभिः दृष्टं खलु प्राप्स्ये इति, तदेव। प्राप्स्यति इति भवति। प्राप्स्यति, प्रथमपुरुषे प्राप्स्यति। कृतस्य कर्मणः फलम् अवश्यं मानवः प्राप्स्यति।
मानवः कृतस्य कर्मणः फलम् और मानवः कृतस्य कर्मफलम्, यू वांट टू कंबाइन कर्मणः फलम् कृतस्य कर्मफलम् मानवः अवश्यं प्राप्स्यते. Man will surely get the result of what he has done, right? अथवा अन्यदपि एकं वाक्यं, लघुवाक्यं, वयं संस्कृत ज्ञानं लप्स्यामहे, प्राप्स्यामहे वत् आप्स्यामहे, ओके, प्राप्स्यामहे, सॉरी, वयं संस्कृत ज्ञानं प्राप्स्यामहे, प्राप्स्यामहे. सर्वेपि अस्माकं श्रोतारः द्रष्टारः ये विद्यार्थिनः दूरविद्यार्थिनः सन्ति ते सर्वेपि संस्कृतज्ञानं सम्यक् प्राप्स्यन्ति इति मम आशा. अस्माकं एतया कक्षया एतया अकाडेम्या याः तत्र यानि यानि कार्याणि क्रियमाणानि सन्ति तानि सर्वाणि दृष्ट्वा अस्माकं छात्राः सर्वेपि सम्यक् ज्ञानं प्राप्स्यन्ति इति अस्माकम् आशा. ओके, फोर्थ, पुनः यू कैन मेक दिस वेरी सिंपल अवे. मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते इति गीतावाक्यं. मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते. मानवः वैकुण्ठं प्राप्य पुनर्जन्म न लभते. मया वाक्यद्वयं कृतं, भवान् करोतु एकं वाक्यं पुनः. इदं पाठं पुनरेकवारं पठामि. हाँ, इदम् एतं पाठम्, एनं पाठं, पाठशब्द पुल्लिङ्ग, तत्र प्रमादः. एतं पाठम्, एनं पाठं पुनः एकवारं पठामः. साधु. अस्मद् तृतीया मया लघुवाक्यं मया ज्ञानं न लब्धम् अथवा मया ज्ञानं सम्यक् न प्राप्तं, मया न दत्तं, मया किमपि न दत्तं, मया किमपि न श्रुतं, और मया श्रुतं, मया दत्तं. वै नेगेटिव यू कैन मेक ए पॉजिटिव सेंटेंस आल्सो. मया संस्कृतं सम्यक् श्रुतं. So that way. So what do you think? You must write down, finish off. Yeah, Abhyasa Sankhya, tell me. 46. Amsha? No. Okay. इदानीं प्रथमा. इदं गृहं वा पुस्तकं वा किमपि किमपि भवतु. पुस्तकं, शरीरं किमपि भवतु. इदं पुल्लिङ्गे. अच्छा, नपुंसके अस्ति. अयं मम गुरुः अथवा किमपि. अयं मम पिता, अयं मम बन्धुः. प्लस आप कर्तव्य आत्मनेपदे विभक्ति. Okay, that all will not write. Yeah.
Then कर्तरि कर्तरि आत्मनेपदी आत्मनि प्राप्स्यति. कृतस्य कर्मफलं पुरुषः अत्रैव किञ्चित् परिवर्तितं मया चेञ्ज् अत्रैव प्राप्स्यति. कृतस्य कर्मफलं पुरुषः अत्रैव प्राप्स्यति इति. चतुर्थ पुनः इति. पुनरेकवारं सन्धि तत्र पुनरेकवारं एतं पाठं पठिष्यामः. अदर्वैस् पठामः. पुनरेकवारम् एतं पाठं पठामः. पञ्चम अस्मद् मया संस्कृतं लिखितम्. और समथिंग मया संस्कृतं श्रुतं. मया संस्कृतम् उक्तं किमपि. एतानि आधारीकृत्य एतानि वाक्यानि बहूनि अन्यानि वाक्यानि रचयितुं शक्यते. सो एकवारं पठतु. इदं मम गृहं पुस्तकम्. इदं पुल्लिङ्ग अयं मम गुरुः. कृतस्य कर्मफलं पुरुषः अत्रैव प्राप्स्यते. पुनः पुनरेकवारम् एतं पाठं पठामः. अस्मत् तृतीय मया संस्कृतं लिखितम् और श्रुतम्. मया संस्कृतं श्रुतं. सो एवं सुसम्पन्नः अयम् अभ्यासः. नूतनश्लोकः 14तमः श्लोकः. 14 शत्रु हनिष्येत अपरानपि. पुनः पठतु. असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी. पदच्छेदम्. असौ मया हतः शत्रुः हनिष्ये च अपरान् अपि ईश्वरः अहं भोगी सिद्धः अहं बलवान्. पदपरिचयम्. असौ अदस् श्रीनिवास सकारान्त. Adasastu viprakrushthe. Adas is used when something is far away. Purnamadaha purnamidam. Idamastu sannikrushte. Adasastu viprakrushthe. Samipat etat. When somebody is very close, etat samipavartina. That sloka I told in the beginning when pronouns were introduced. Anyway, maya asmat shabda hataha. हतः अकार वस्तुतः क्तान्त प्रयोगः अत्र हन् इति धातोः क्तान्त प्रयोगे हत इति भवति बट ट्रीटेड एज अकारान्त पुल्लिंग शत्रुः बिकॉज दिस शत्रु इज द नाउन दिस इज विशेषण हत इति शब्दः विशेषणत्वेन प्रयुक्तः कस्य विशेषणत्वेन
शत्रुः इति शब्दस्य विशेषणत्वेन. इट इज एन एडजेक्टिव टू द शत्रु, देयरफॉर अतः. हनिष्ये हन् इति धातु. कर्तरि आत्मनेपदे रुट् उत्तम पुरुष एकवचन. च अव्ययम्. अपरान् अकार सर्वनाम पुल्लिंग द्वितीय बहुवचन. अपि अव्ययम्. ईश्वरः अकार पुल्लिंग प्रथमा एकवचन. अहम् अस्मचं. शब्द अकार सर्वनाम प्रथमा एकवचन. अहं पुनः सेम. भोगी भोगिन शब्द नकार पुल्लिंग प्रथमा एकवचन. सिद्धः अकार पुल्लिंग प्रथमा एकवचन. अहं पुनः सेम. बलवान् बलवत् शब्द नकारांत पुल्लिंग प्रथमा एकवचन. सुखी. सुखिन शब्द नकारांत पुल्लिंग प्रथमा एकवचन. अत्र नकारान्त शब्दद्वयमस्ति. भोगिन् सुखिन्. अनन्तरम् अधः शब्दः अन्यः भिन्नः अस्ति. सो विल सी द आकांक्षा श्रीनिवास. हतः किल्ड. हन् इति धातोः क्तान्ते हतः. मारितः. निहतः. निहतः इति तत्र प्रयोगः अस्ति. निहतः. कः हतः? हू इज किल्ड? असौ कः? दिस पर्सन इज किल्ड. असौ. अयं पुरुषः हतः. असौ कः? हू इज दिस? असौ शत्रुः. दिस इज द एनिमी किल्ड बाय मी. केन हतः? बाय whom is he killed? मया हतः. By me is killed. Aham hanishye. I will kill. Hataha is a passive verb. Hanishye is future tense. Aham hanishye. I will kill. I shall kill. Kan api hanishye. Whom will I kill? अपरां शत्रूनपि हनिष्ये. Other enemies also I will kill. Aham कीदृशः अस्मि. This is अस्मि. Oh, this is अस्मि. अच्छा, okay. अस्मि, I am. Aham कीदृशः अस्मि. I am like what? अहम् ईश्वरः अस्मि. I am the Ishvara, controller. Punascha aham कीदृश. Again, how am I? अहं भोगी. I am the enjoyer. Punascha कीदृशः. Again, what type like? अहं सिद्धः. I am the Siddha. I am the Dhanyah. Punascha कीदृश. Again, like what I am? अहं बलवान्. I am the mighty. Punascha कीदृश. Again, like what I am? अहं सुखी. I am the happy guy. So, एवं चिन्तनं भवति. कस्य चिन्तनं वयं पश्यामः. अन्वयं पठतु श्रीनिवास. असौ शत्रुः मया हतः. अपरानपि हनिष्ये च. अहम् ईश्वरः. अहं भोगी. अहं सिद्धः. बलवान् सुखी च अस्मि इति अज्ञानमोहिताः वदन्ति इति श्लोकस्थ विषयेन सह अन्वय. सो this is going with the following sloka. Asau shatruhu, this enemy maya hataha is killed by me. Aparan api hanishye cha, and I will kill others also. Aham Ishvaraha, I am the Lord. Aham bhogi, I am the enjoyer. Aham siddhaha, I am the blessed fellow. Balavan, I am the mighty, sukhi, happy person, asmi. Iti, thus, ajnana mohitaha, people who are deluded by ignorance, vadanti, they say, agrima slokastha vishayena saha, along with the subject coming in the following sloka, this is linked up. Now, padartham Srinivas. Padam asau. Eshaha. Shatruhu ripu. Maya madvara. Maya is Maya madvara. Hataha maritaha. Aparan api api. Hanishyecha marayishyami cha. Marayishyami cha. Aham aham. What can be substitute for aham? Ishvaraha. Aham aham. Bhogi. Aham aham. Siddhaha. साधयितुं समर्थः. अष्ट सिद्धियुतः. Actually, Siddha is a Siddha Purusha is a yogi. What he has explained. Ashta Siddhi Yutaha. Ashtabihi Siddhibihi Yaha Yuktaha Bhavati Sa Siddhaha Bhavati. Patanjali Mahoda Mahanubhavena Tatra Likitam Kalu. योगशास्त्रम योगशास्त्रे तत्र अष्टसिद्धयः वर्णिताः सन्ति. योग अभ्यासद्वारा सिद्धयः स्वयम् आगच्छन्ति, परन्तु
साधु योगी सिद्धिं प्राप्य तत्र न मुह्यति। वस्तुतः योगी सिद्धि लाभानन्तरं सिद्धिप्राप्त्यनन्तरं तत्र मोहः न मुह्यति, मोहः न संभवति तस्य मनसि। सिद्धयः स्वयम् आगच्छन्ति योगिनः विषये इति स्वयं पतञ्जलिना तत्र उक्तं तत्र योगशास्त्रे। सो पुनः तत्र अन्यदपि कथितं, अन्य विषयः अपि कथितः। देयर इज वन मोर थिंग सेड अबाउट दिस। सिद्धास आर दोज पीपल दे से हु कैन सी अदर्स बट वी कैन नॉट सी देम। They are gifted with the power of seeing all other people, but all others cannot see them. Such people are also. There is one beautiful Subhashita Srinivas. What a wonderful. One poor man says, thanks to poverty, I am just recollecting the Sanskrit sloka. हे दारिद्र्य नमस्तुभ्यं, हे दारिद्र्य नमस्तुभ्यं, सिद्धोहम त्वत्प्रसादतः, सिद्धोहम त्वत्प्रसादतः। ओ पॉवर्टी, salutation to you. I have become a siddha because of your grace. One is wonderstruck why this fellow is praising poverty. Everybody curses poverty. And then he chamatkara is in the second line. Siddhoham tvat prasadatah pashyamyaham lokan sarvan. I am not getting the order. Pashyamyaham sarvan lokan. I am seeing all the people. Na kaschit mam pashyati. The order is missing definitely. I am able to see all people, but nobody sees me. So just now I told you, a Siddha Purusha is one who can see all, but others cannot see. So this, keeping this idea in the poem, he says, He Daridrya Namastubhyam Siddhoham Tvat Prasadatah Sarvanaham Pashyami Namam Pashyati Kaschana, something like that. I can see all other people, but nobody can see me. So that is the meaning of Siddha. Understand, Srinivas? Yes. This poem is wonderful that way. Balavan? Shaktiman. Then Shaktiman means there is one serial in India. Children's favorite, Shaktiman. Balashali. Sukhi, Sukhavan, happy. So Bhavartham, very simple meanings are there. Aham amun shatrun maritavan anyan shatrunapi marayishyami aham sarva samartah bhoga samagri yuktah sarvam sadhayitum samartah shaktishali prasannah सुविधा संपन्नः च अस्मि। संस्कृत भावार्थः एवमस्ति। अहम अमुम शत्रुं मारितवान्। अमुम एनम एतम। Now this amum shabda is used here. Srinivas, better you recall it once. असौ प्रथमा, असौ अमु अमी प्रथमा पुल्लिंगे। अदर शब्दस्य पुल्लिंगे प्रथमा विभक्तौ रूपाणि एकवचने असौ, द्विवचने अमू, बहुवचने अमी अमी इति भवति। स्त्रीलिंगे असौ तत्रापि असौ अमू इति द्विवचनम् अमूः इति बहुवचनम्। द्वितीयायाम् अमुम, that is what is used here. Amum Srinivasya. Amum, amu, amoon पुल्लिंगे। अमुम अमु अमून। मम प्रार्थना अस्ति सर्वे छात्राः एकवारं शब्दमञ्जरीं उद्घाट्य ओपनिंग द शब्दमञ्जरी बुक प्लीज लुक टू एतं शब्दं तत्र पश्यन्तु। अधः शब्दः सकारान्तः अधः शब्दः। श्रीनिवास। सो अमुम अमु अमून इति भवति।
So this is aham amum shatrum etam enam shatrum maritavan. I have killed this enemy. Anyan shatrunapi marayishyami. I will also kill the other enemies. Aham sarva samartaha. I am all capable. Bhoga samagri yuktaha. I have all the gadgets for enjoyment. Samagri, what do you say otherwise? I have all the gadgets of enjoyment. Sarvam sadhayitum samartaha. I can achieve anything. Shaktishali, I am powerful. Prasanna, happy. Suvidha sampanna, with all the comforts. I am iti ajnana mohitaihi katyate. This is said by people deluded by ignorance. There is a note here I have made. Shankaracharya says here in this sloka, Srinivas, Siddhoham sampannaha. I am very rich, Siddha. Putraihi pautraihi naptrubihi na kevalam. I am not only sampannaha, rich, having putra, pautra, naptru, sons, grandsons and great grandsons. Na kevalam manushoham. I am not simply a man. This is how the deluded person thinks. Na kevalam manushaha aham balavan. I am very mighty, bali. Anye tu bhumi bharaya avatirnaha. He thinks anye manavaha bhumi bharaya avatirnaha. They have just come to this world only and they have become the burden. They have come to be burden on this earth. Others, I am only capable. That is what the अज्ञान मोहितः पुरुषः एवं चिन्तयति इति आदिशंकरेण तत्र उक्तं गीता टीकायां. सिद्धोऽहं सम्पन्नः पुत्रैः पौत्रैः नप्तृभिः न केवलं मानुषोऽहं बलवान् सुखी अन्ये तु भूमिभाराय अवतीर्णाः. The last line is very powerful. अन्ये तु, others, भूमिभाराय अवतीर्णाः. Others have come to this planet only become the burden on the earth. Bhumi bharaya avatirna anya manava aham kevalam siddha sukhi balavan iti chintayati mohitah purusha. What Bhartrihari says, Subhashita, is somewhat close to that. Yesham na vidyana danam na tapona danam etc. Te manushya loke bhuvi bhara bhutaha te bhuvi bhara bhutaha manushya rupena mrugascharanti. That sloka we will study later. Okay, Srinivas. But in the English translation, what is there? Read. That enemy has been killed by me. Asau does not mean that this enemy. And I shall kill others as well. Everything is okay, just that should be made to. Vyakarnam Pashama, Srinivas. Sandhi. Shatrur Hanishye. Shatruhu Anishye, Visarga Sandhi. Chaparan. Savara. Ishwaroham. Siddhoham. Hataha Kridanta Dvayam. Hataha Hanukta Siddha Siddhiti Dhatu Ta Taditantaha Bhogi Bhoga Ini Balavan Bala Matup Sukhi Sukha Ini Sukhi Sukhin Paryayavachinah Shabdadvayam Ishwaraha Ishaha Paramatma Shasta Niyanta. So ete sarvepi paryaya shabdaha, synonyms. These are Prabhu, Ishaha, Paramatma, Shasta, Niyanta. Shatruhu, Arihi, Ripuhu, Vairi, Dvit. This is Shakaranta Shabda. Dvish, Dvit, Dvishau, Dvishaha. Prathama Vibhaktau Srinivas. Dvit, Dvishau, Dvishaha iti rupani bhavanti. Prathamayam. Dvititi prathama ekavachanam. Dvitiyayam dvisham dvishau dvishaha. Trutiyayam dvisha dvidbhyam dvidbihi evam rupani gachanti. Punah tatra shabdamanjarim pashyantu sarve. Ayam shabdastu shakarantaha dvid shabdaha asti. Pullinge. Dvid nama vairi.
रिपुः हरिः मतुवर्तक प्रत्यये जस्ट वाच मतुप used in this balamasya asti iti balavan, that is matup. Then abhyasa sapta chatvarimshah Srinivasa sapta chatvarimshah abhyasa. Ishvarah aham becomes Ishvaroham. Siddhaha aham becomes Siddhoham. Kaha aham Koham. Kaha aham becomes Koham. Similarly, Saha aham becomes Soham. Soham. There is one company by this name, Soham Construction Company in India. So, Ramaha api becomes Ramopi. Deshaha asti Deshosti. Amaraha Ajaraha Amarojaraha. Amarojaraha. Purvarupa. Visarga only. Amarojaraha. Amaro put avagra Jaraha. Amarojaraha. What is the meaning of Amaraha? Without death. Ajaraha? Without old age. Avidyamana Jara Yasya Saha. Jara iti old. द्वितीय अंश एकपदं लिखत भोगः अस्य अस्ति इति Bhogi. For now, by adding in pratyaya, by adding matu pratyaya, how the derivative nouns are coming, that is shown here. Bhogaha asya asti. He has the bhoga, enjoyment. Therefore, he becomes bhogin. And pratama is given bhogi. Otherwise, bhogavan. Rogaha asya asti iti rogavan. Then Bhogavan, Bhogavati, Bhogavat, that is derived in three genders again further, if you recall. Tavatu Pratyanta. Srinivas. Rogavan, Rogavati, Rogavat. That you have to remember. Sukhamasya asti, Sukhi, Sukhavan. Balamasya asti, Bali, Balavan. Dhanamasya asti, Dhani, Dhanavan. Rupamasya asti, Rupi, Rupavan. Both mean same. Rupi means handsome. Rupavan means handsome. Gunaha asya asti Guni Gunavan. Yogaha asya asti Yogavan. Yes, Yogavan, correct. Yogavan. Yogavat Shabda. So, rapidly sum up. Rogi, Rogavan. Sukhi, Sukhavan. Bali, Balavan. Dhani, Dhanavan. Rupi, Rupavan. Guni, Gunavan. Yogi, Yogavan. But this Yogavan Shabda is not used much as Yogi Shabda is used, isn't it? Yogavan is not used. Sutiyamshaha upasarga sargam yojayitva Shabda nirmanam kuruta. Okay. Shabda nirmanam, not a vakya. Okay. Sukam becomes Sukam. Durkam becomes Dukkam. Now here Visarga changes to, Refa becomes Visarga Srinivas. Dukkam. Not Durkam. You know that. Dukkam. Sulabham. Sulabham only. As it is you write Sulabham. Then Durlabham. Durlabham. Then Refa comes over. Durlabham. Sugamam. Sugamam only. Same. Durgamam, Durgamam, Durgamam. Refa over Ga. Sujanaha, Sujanaha. Durjanaha, Durjanaha. Subuddhihi, Subuddhihi, as it is. Durbuddhihi, Durbuddhihi. So, you know the meaning, na? Su means good. Dur means bad. Then Chaturtamshaha. श्लोकानुसारम अहम पदस्य विशेषण पदैः रिक्तस्थानम्. Sorry, you check now, Srinivas. Aham Ishwarah Asmi. Aham विमोहितः पुरुषं कथं चिन्तयति आत्मनः विषये. अत्र अहम् अस्मि. कीदृशोऽस्मि श्लोके
भोगी अस्मि, अहम भोगी अस्मि, पुनः अहम सिद्धः अस्मि, इदानीं सर्वाणि श्लोकस्थानि पदानि श्रीनिवासः। अहम ईश्वरः अस्मि, अहम भोगी अस्मि, अहम सिद्धः अस्मि, अहम बलवान अस्मि, अहम सुखी अस्मि। सुखी सुखवान इति न सुखवान इति प्रयोगः अस्ति, परन्तु अहम सुखी अस्मि, भोगी अस्मि, सिद्ध अस्मि, सिद्धोस्मि, बलवान अस्मि, सुखी अस्मि इति उचित मेलनं। नाउ जॉइन प्रॉपर्ली। असौ गोज विथ केन पदेन संगच्छति। असौ कियान् कालः आवश्यकः श्रीनिवासः? असौ इति सर्वनामशब्दस्य को वा अर्थः अत्र दक्षिणपक्ष अयम् असौ अयम् ईश्वरः परमात्मा फोर्थ शत्रुः हरिः हतः मारितः मया ईश्वरेण अपरान् अन्यान्। सो असौ इक्वलेंट इज अयम् ईश्वरः परमात्मा शत्रुः हरिः हतः मारितः मया ईश्वरेण अपरान् अन्यान्। 2 4 5 6 1 3 if you want the numbers 2 4 5 6 1 3 these are the answers. षष्ठांशं कोष्ठकस्थेन उचित क्रियापदेन रिक्तस्थानं पूरयत. Now pick up from the koshtaka and fill in. Aham shatrum hanishye. I will kill the enemy. Aham dhanam aham bhojanam karishye only. Bhojanam karishye only. Aham bhojanam karishye. I will eat the food. Aham bhikshukaya vastram dasye. I will give cloth to the beggar. Aham bhiksham yachishye. So quickly done. Shatrum hanishye, dhanam prapsye, bhojanam karishye, vastram dasye, bhiksham yachishye. सर्वाण्यपि अत्र क्रियापदानि कस्मिन् काले अस्ति? भविष्यति काले. भविष्यति काले लृटि उत्तमपुरुष प्रयोगाः. अंतिम सप्तमांशः अन्वय पूर्णम्. Yeah, you can do that. अन्वयार्थ. असौ शत्रुः मया हतः अपरान् अपि हनिष्ये च. अहम् ईश्वरः, अहं भोगी, अहं सिद्धः, बलवान्, सुखी च अस्मि. That's it. अस्मि. So एवं चतुर्दशः श्लोकः समाप्तः. इदानीं नूतनश्लोकः 15 श्लोकसङ्ख्या 15. श्रीनिवास पठामः. आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः. पुनः एकवारं पठतु भवान्. आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि बोधिष्य इत्यज्ञानविमोहिताः. Yes. पदच्छेदम्. आढ्यः अभिजनवान् अस्मि कः अन्यः अस्ति सदृशः मया यक्ष्ये दास्यामि मोदिष्ये इति अज्ञान विमोहिताः. पदपरिचयम्. आढ्यः अभिजनवान् अभिजनवत् शब्द तकारान्त. अस्मि अन्यानि रूपाणि द्विवचनं बहुवचनं स्मर्तुं शक्यते.
अस्मि उत्तमपुरुषे अस्मि खलु द्विवचने बहुवचने के रूपे कथं रूपद्वयं भवति अस्मि विवचनं अस्मि स्वः स्मः अस्मि स्वः स्मः प्रथमपुरुषे थर्ड पर्सन अस्ति सन्ति मध्यमपुरुषे असि स्थः स्थ तत्त्वमसि श्वेतकेतो असि स्थः स्थ इति मध्यमपुरुष प्रथमपुरुषस्तु अस्ति स्तः सन्ति उत्तमपुरुषे अस्मि स्वः स्मः इति रूपाणि न कदापि विस्मर्तव्यानि स धातुः अनन्तरं सदृशः कः मकारान्त सर्वनाम अन्यः अकारान्त सर्वनाम अस्ति पुनः अस कर्तरि प्रथमपुरुष सदृश मया अस्मद् यक्ष्ये आत्मनेपदी लुट् भविष्यत्काले उत्तम यक्ष्ये यक्ष्यावहे यक्ष्यामहे दास्यामि लुट् पुनः दास्यामि दास्यावः दास्यामः मोदिष्ये मुद लुट् मोदिष्ये मोदिष्यावहे मोदिष्यामहे इति अव्ययम् अज्ञानविमोहिताः इदानीम् आकाङ्क्षां तावत् वदन्ति से कॉल से के वदन्ति हु टेल हु से people deluded by ignorance say this like what evam vadanti ajnana vimohitaah kim iti vadanti what do the deluded people deluded by ignorance say asmi I am iti asmi iti aham asmi iti कीदृशः अस्मि इति I am like what they say आढ्यः I am very rich opulent इति आङ्ग्लभाषायां कश्चन शब्दः अस्ति opulent means very आढ्यः अस्मि पुनश्च कीदृशः अस्मि इति again like what am I they say born in a noble family अभिजनवान् अज्ञान विमोहिताः पुनः किम इति वदन्ति again what do they call these people deluded अस्ति is अस्ति okay अस्ति इति there is one कः अस्ति इति who is there they say who else is there they say it should be understood everywhere te vadanti iti anyah kah asti who else is there thus they say and then kena sadrushah anyah kah asti iti similar to whom the other person is there who no just a minute who else is with similar to whom they say who else is similar to whom they say similar to me who else is there they say ajnana vimohitaah punascha kim iti vadanti the deluded people with ignorance what else they say yakshe iti he will say I will sacrifice yakshe iti I will sacrifice punascha kim iti vadanti again what do they say he will say they will say I will give punascha kim iti vadanti again what do they say I will enjoy. So this is how the ajnana mohitaah, ajnanena mohitaah janaah evam vadanti iti. Anvayartham Srinivas Patat. Aham adhyah abhijanavan asmi maya sadrushah anyah kah asti yakshye dasyami bodhishye iti ajnana vimohitaah. Aham adhyah I am very rich, opulent, abhijanavan asmi, I am born in a very good family. Maya sadrushaha, similar to me, anyah kaha asti, who else is there? Yakshye, I will sacrifice, I will perform sacrifice. Dasyami, I will give donations. Modishye, I will enjoy. Iti, thus, ajnana vimohitaha vadanti, people deluded by
ignorance, say like this. Padartham Srinivas. Adhyaha, dhani, dhanavan, abhijanavan, bahujana yutaha, abhijanena, abhijanavan. Abhijana means having many people also. Noble family also. Family, noble descent. Abhijana means noble descent. Abhijanavan means I am a noble person. Asmi. Asmi iti Srinivas. Asadhatoho lati rupam kalu. Asmi idanimeva smaritam asmavihi. Smrutam asmi swaha smaha iti. Asya धातोः अर्थे एव वृत्त इति कश्चन अन्यः धातुः अस्ति. वृत्त वर्तते इति प्रथमपुरुषे वर्तते वर्तेते वर्तन्ते. मया उक्तं बहु कालात् पूर्वं ईज आङ्ग्लभाषायाम् ईज इति क्रियापदस्य तत्र 4 क्रियापदानि सन्ति अस्माकं संस्कृतभाषायाम्. अस्ति इति एकं, भवति इति अन्यत्, तत्र द्वे क्रियापदे परस्मै पदे वर्तेते. द्वे क्रियापदे आत्मनेपदे वर्तेते. अत्र इदानीं पश्यतु. अस्मि इति वर्ते इति. ओहो, अहम् अस् धातोः कथयामि. अस्मि वर्ते. वर्ते इति उत्तमपुरुषे. प्रथमपुरुषे वर्तते इति भवति. अस्ति वर्तते, अस्मि वर्ते. अच्छा, वर्ते इति धातोः रूपद्वयं वक्तुं शक्यते वा? वर्ते, वर्तावहे, वर्तामहे. मया सदृशः, मत् सदृशः, मेरे नो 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 मया सदृशः मीनिंग मत् समः, इक्वल टू मी. अन्यः कः? अपरः कः? अस्ति. नाउ हियर इज गिवन अस्मि वर्ते, उत्तमपुरुष अस्ति वर्तते. यक्ष्ये, यजनं करिष्ये. दास्यामि, मोदिष्ये, आमोदं करिष्यामि. इति एवं अज्ञानविमोहिताः, अज्ञानमूढाः मोहं भ्रमपरम्परां प्रापिताः. विविधं मोहं. सो योगेन दानेन वा सदृशो मया नास्ति इति. योगेन दानेन वा मया सदृशः अन्यः न कोऽपि अस्ति इति. धनेन कुलेन वा इति. अज्ञानविमोहिताः नाम मोहं विविधं भ्रमं प्रापिताः जनाः. दट इज व्हाट. ओके, भावार्थं श्रीनिवास. अहं धनवान् बहुजनयुतः अस्मि. मत् समानः अन्यः अस्मिन् जगति न वर्तते. या, अहं धनवान्, वेरी सिंपल. आई एम रिच. बहुजनयुतः अस्मि. अभिजनवान् इति पदस्य बहुजनयुतः इति अर्थः अत्र दत्तः, परन्तु अभिजनवान् इति पदस्य कुलीनः इति अर्थः सम्यक् भवति इति अहं चिन्तयामि. मत्समः एतदपि भवतु तत्र. मत्समः इक्वल टू मी, अन्यः अस्मिन् जगति न वर्तते. इक्वल टू मी देयर इज नो वन इन दिस वर्ल्ड. अहं यज्ञान् करिष्यामि, आमोदं करिष्यामि इति अज्ञानेन विमूढाः गर्वेण वदन्ति. Myself, aham yajnan karishyami, I will perform the sacrifices. Amodam karishyami, harsham prapsyami, I will enjoy. Iti, thus, ajnanena vimudhaha, deluded by ignorance, garvena vadanti, say like this proudly. So here, amodam karishyami means harsham prapsyami iti. So I will perform the sacrifices, I will enjoy, rejoice. This is how the deluded people speak very arrogantly. Atra vayam sthapayama. Shubham bhuyat.